नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इदानीम् अस्माभिः लोट् लकारः द्रष्टव्यः अस्ति। एद् धातोः लोट् लकारः, तत्र एदवृद्धौ इति धातोः लोट् लकारे प्रथमपुरुष एकवचनविवक्षायां लोट् च विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् लोट् च इति सूत्रक्रमः। तत्र विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु अर्थेषु लोट् लकारः भवति। यदि आशीरर्थः अपेक्षितः तदानीम् आशीरर्थे आशिषि लिङ्ग्लोटौ इति सूत्रेण लिङ्ग्लकारः आशीर्लिङ्ग्लकारः लोट् लकारश्च भवति। अतः द्वाभ्याम् उभाभ्यां सूत्राभ्याम् अत्र लोट् लकारः विधीयते। एध् लोट्, एद् धातुः आत्मनेपदी, अनुबन्धलोपे एध् ल लस्य इत्यधिकृत्य तिप्तश्च इत्यादि सूत्रेण ल इत्यस्य स्थाने त इति आदेशे एध् त इति जाते। त इत्यस्य तिंशित् सार्वधातुकमित्यनेन सार्वधातुकसंज्ञायां कर्तरि शप् इति सूत्रेण शप् विकरणप्रत्ययः एध् शप् त इति अस्ति। हलन्त्यं लशक्वतद्धिते तस्य लोपः अनुबन्धलोपे अ इति अस्ति। एध् आत एधत इति अस्ति। इदानीं टितात्मनेपदानां टेरे अयं टिल्लकारः, अतः टितो लस्य ङिताम् आत्मनेपदानां टेः एत्वं स्यात् इति एत्वे एधते इति जाते। एधते इत्यवस्थायाम् इदानीं सूत्रम् आम् एतः इति। आम् एतः इति पदच्छेदः द्विपदं सूत्रम्। आम् इति प्रथमा विभक्ति एकवचनं विधीयमानम्, अनेन सूत्रेण आम् आदेशः विधीयते। एतः इति एत् इति शब्दस्य षष्ठी विभक्ति एकवचनम्। एतः नाम एकारस्य स्थाने आम् स्यात् इति। लोटो लङ्वत् इति सूत्रात् लोटः इति षष्ठ्यन्तं पदमनुवर्तते। एवञ्च सूत्रार्थः लोटः एकारस्य आम् स्यात् इति। पश्यतु अत्र एधते इति लोट् लकारः अस्ति। लोट् लकारस्य एकारस्य आम् स्यात्। आमे एध् अत् आम् एधताम् इति रूपं सिद्ध्यति। अग्रे एदवृद्धौ इति धातोः लोट् लकारे मध्यमपुरुषद्विवचनविवक्षायाम् एध् लोट् लोट् च आशिषिलिङ्ग् लोटौ एध् ल एध् आतां लस्य तिप्तश्चि। इदानीं सार्वधातुकसंज्ञायां शप् एध् अनुबन्धलोपे एध् आ आताम् एध आताम् इति स्थिते। इदानीं टितात्मनेपदानां टेरे इति सूत्रेण आम् इत्यस्य एत्वे आते इति जाते। एध् अ आते आतो ङितः अतः परस्य ङिताम् आकारस्य इ स्यात्। सार्वधातुकमपित् अपित् सार्वधातुकं ङिद्वत् स्यात् इति अत्र ङिद्वद्भावः। आतो ङित अतः परस्य ङिताम् आकारस्य इ स्यात्। इ इति आदेशे एध् अ इ ते। इदानीं लोपोयोर्वलि यकार वकारयोः लोपः स्यात् वलिपरे इति यकारस्य लोपे एध् अ इ ते इति अस्ति। इदानीम् आमेतः इत्यनेन ते इति एकारस्य आम् लोटः एकारस्य आम् स्यात्। एध इ ताम् इति जातम्। इदानीम् आद्गुणः इत्यनेन गुणे एधेताम् इति रूपम् एधेताम् इति। अग्रे बहुवचनविवक्षायां झ प्रत्यये शपि अनुबन्धलोपे एध् अ झ इति अस्ति। झोन्तः प्रत्ययावयवस्य झस्य अन्तित्यादेशः स्यात् इति अन्तादेशे टितात्मने इत्यनेन एत्वे एध् अ अन्ते एध अन्ते इति अस्ति। इदानीम् ए इत्यस्य आमेतः इत्यनेन आम् एध अन्त आम् एध अन्त आम् इति अस्ति। अतो गुणे इत्यनेन गुणे एधन्ताम् इति। अग्रे एदवृद्धो धातोः लोट् लकार मध्यमपुरुष एकवचनविवक्षायां थास् प्रत्यये एध् थास् शप् थासस्य टितोलस्य थासः से स्यात्। अयं टिल्लकारः, अतः थासः से आदेशे एध् अ से एध से इति अस्ति। इदानीम् अत्र एकारस्य सवाभ्यां वामः इत्यनेन व इति आदेशः एध् आ स व एधस्व इति रूपं सिद्ध्यति। इदानीम् अस्माभिः सवाभ्यां वामौ इति सूत्रं पठनीयमस्ति। तदर्थं सूत्रमाह सवाभ्यां वामौ। सवाभ्यां वामौ इति द्विपदं सूत्रं। सवाभ्याम् इति पञ्चमी विभक्ति द्विवचनं। वामौ इति वाम इति शब्दस्य प्रथमा द्विवचनं विधीयमानम्। अनेन सूत्रेण वु इति आदेशः एवं अम् इति आदेशश्च विधीयते।
लोटो लङ्वत् इति सूत्रात् लोटः इति षष्ठ्यन्तं पदमनुवर्तते। आमेतः इति सूत्रात् एतः इति षष्ठ्यन्तं पदमनुवर्तते। सवाभ्याम् इति पञ्चमी श्रवणात् तस्मादित्युत्तरस्य इति परिभाषा उपतिष्ठते। सकार वकाराभ्याम् अव्यवहितपरस्य एकारस्य व इति एवं अम् इति आदेशः विधीयते। एवञ्च सूत्रार्थः सवाभ्यां परस्य लोडेतः क्रमात् वामौ स्तः एधस्व इति। अत्र पश्यतु लोट्लकारः वर्तते, एकारः वर्तते, सकारात् परे एकारः अस्ति, अतः एकारस्य व इति आदेशः। एध आ स व एधस्व। अग्रे लोट् मध्यमपुरुषद्विवचनविवक्षायाम् आथाम् इति प्रत्ययः। एध अ आथाम् इदानीं टितात्मने पदानां टेरे इत्यनेन एत्वे एध अ आथे इति जातम्। इदानीम् आतो ङितः, अतः परस्य ङितामाकारस्य इ स्यात्। एध इ थे। एध इ थे। इदानीम् आद्गुणः इत्यनेन थे इति अस्ति। आमेतः लोटः एकारस्य आम् स्यात् इति आत्वे एध इ थाम्। आद्गुणः इत्यनेन गुणे एधे थाम् इति रूपं सिद्ध्यति। अग्रे मध्यमपुरुष बहुवचनविवक्षायां ध्वं प्रत्ययः शप् एध आ ध्वं टितात्मने पदानां टेरे इत्यनेन अम् इत्यस्य एकारे एध आ ध्वे इति अस्ति। इदानीम् एकारस्य सवाभ्यां वामौ इत्यनेन अम् इति आदेशः। लोड् एतः सकारवकाराभ्यां परस्य एतः अम् स्यात् इति अमादेशे एध आ ध्व अम् एधध्वम्। पुनः अत्र टितात्मने पदानां टेरे इति एत्वं न भवति। कुतः इत्युक्ते अमादेशविधानसामर्थ्यात्। यदि अत्र एकारः अपेक्षितः स्यात् तदानीं सवाभ्यां वामौ इत्यत्र सवाभ्यां वामवौ इति अन्यत् किमपि अन्यथा सूत्रं कुर्यात् पाणिनिः। अग्रे एतदातोः लोट्लकार उत्तमपुरुष एकवचनविवक्षायाम् इट् इति ल स्थाने इट् इति आदेशः। एध इट् अनुबन्धलोपे शपि एध आ इ एध आ इ इति स्थिते टितात्मने पदानां टेरे इत्यनेन एत्वे एध आ ए इति अस्ति। इदानीम् अतो गुणे अपदान्तादकारात् गुणे परतः पररूपम् एकादेशः स्यात् इति अकार एकारयोः स्थाने एकारः एकादेशः भवति। एध इति एधे इति जातम्। इदानीम् एत ऐ इति एकं सूत्रम्। एत ऐ इत्यनेन लोडुत्तमस्य एकारस्य ऐ इति आदेशः विधीयते। ऐ इति आदेशः भवति चेत् एधै इति रूपं सिद्ध्यति। तर्हि एत ऐ इति सूत्रे किम् अनुवर्तते, अर्थः कः इत्यादिकं सर्वम् इदानीम् अस्माभिः पठनीयं। तथा हि सूत्रम् एत ऐ। पदच्छेदः एतः ऐ इति पदच्छेदः द्विपदं सूत्रम्। एतः इति एत् इति शब्दस्य षष्ठी विभक्ति एकवचनम्, ऐ इति लुप्तप्रथमा विभक्ति एकवचनम्। ऐकारः अनेन सूत्रेण विधीयते। लोटो लङ्वत् इति सूत्रात् लोटः इति षष्ठ्यन्तं पदमनुवर्तते। आडुत्तमस्य पिच्च इति सूत्रात् उत्तमस्य इति षष्ठ्यन्तं पदमनुवर्तते। एवञ्च सूत्रार्थः एतै इति सूत्रस्य सूत्रार्थः लोडुत्तमस्य एत ऐ स्यात् इति। लोडुत्तमस्य एकारस्य ऐकारादेशे एधै इति रूपं भवति। अग्रे उत्तमपुरुषद्विवचनविवक्षायां वहि प्रत्ययः शप् अनुबन्धलोपः एध आ वहि इति अस्ति। टितात्मने पदानां टेरे इत्यनेन एत्वे एध वहि इति जातम्। इदानीम् एध वहि इति जाते अत्र एकं सूत्रं मया न लिखितम्। आडुत्तमस्य पिच्च इत्यनेन आडागमः भवति। लोडुत्तमस्य आडागमः स्यात् सः अपिच्च इति। वहि इत्यस्य आडागमे टित्वात् आद्यवयवे एध आ वहि वहे। इदानीम् अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घे एधा वहे। अतो दीर्घो यनि अदन्तस्याङ्गस्य दीर्घः स्यात् यञादौ सार्वधातुके परे इति। इदानीम् अतो दीर्घो यनि इत्यस्य स्थाने आडुत्तमस्य पिच्च इति आडागमः इति वक्तव्यम्। एधा वहे इति जाते एत ऐ लोडुत्तमस्य एतः ऐ स्यात् इति
एधावहै इति रूपम्। एवमेव एधामहै महिं प्रत्ययः अनुबन्धलोपे महि सार्वधातुकसंज्ञा शप् अनुबन्धलोपः एध् आ महि टिदात्मनेपदानां टेरे इत्यनेन एत्वे एध् आ महे इति अस्ति। इदानीम् अत्र आडुत्तमस्य पिच्च इत्यनेन महे इत्यस्य आडवगमः टित्वात् आद्यवयवः ततः अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घे अत्र अतो दीर्घो यञेति न आडुत्तमस्य पिच्च इति वक्तव्यम्। एधा महे इति अस्ति। एत ऐ लोडुत्तमस्य एत ऐ स्यात् इति ऐस्त्वे एधामहै इति रूपं सिद्ध्यति। अग्रे एदवृद्धो इति धातोः लङ्लकारे प्रथमपुरुष एकवचनविवक्षायां लङ्लकारविधायकं सूत्रमस्ति अनद्यतने लङ् इति। भूतानद्यतनार्थवृत्तेः धातोः लङ् स्यात्। एध् लङ् अनुबन्धलोपे एध् लस्य इत्यधिकृत्य आडजादीनाम् इत्यनेन आडागमः। अजादि धातूनां यद्यपि लुङ्लङ् षुडुदात्तः इत्यनेन अडागमः प्राप्तः। अडागमे प्राप्ते यदि धातुः अजादिः वर्तते तदानीम् अट् इति आगमः न भवति किन्तु आट् इति आगमः भवति। आडागमे टित्वात् धातोः आद्यवयवे आद्यन्तौ टुकितौ इति सूत्रेण अनुबन्धलोपे आ एध् लु इति जाते। इदानीं लस्य इत्यधिकृत्य तिप्तश्च इति सूत्रेण त इति प्रत्ययः आदेशः आ एध् त इत्यस्य सार्वधातुकसंज्ञायां कर्तरिशपि शपि अनुबन्धलोपे आ एध् आ त इति अस्ति। इदानीम् आटश्च आटः अचिपरे वृद्धिरेकादेशः स्यात् इति वृद्धौ ऐध् आ त ऐधत इति रूपम्। अग्रे द्विवचनविवक्षायाम् आतां प्रत्यये आ एध् शप् आताम् आ एध् अ आताम्। इदानीम् आटश्च इति वृद्धौ ऐध् अ आताम्। आतोङितः अतः प्रसंगितामाकारस्य इ स्यात् इति इय इति आदेशः। ऐध इय ताम् लोपोयोर्वलिति लोपः ऐध इ ताम्। आद्गुणः इत्यनेन गुणे ऐधे ताम् इति रूपम्। अग्रे प्रथमपुरुष बहुवचनविवक्षायाम् एध् लङ् एध् ल आडजादीनाम् आटागमः आ एध् ल झ आ एध् झ। इदानीं सार्वधातुकसंज्ञा शप् अनुबन्धलोपः आ एध् आ अन्त झोन्तः प्रत्ययावयवस्य झस्य अन्त् इत्यादेशः स्यात् इति अन्तादेशे अत्र अकारः लेखनीयः। ऐध् आ अन्त। इदानीम् अतो गुणे इति सूत्रेण अपदान्तादकारात् गुणे परतः पररूपमेकादेशः स्यात् इति अकार अकारयोः स्थाने एकः अकारः आदेशः भवति ऐधन्त। अग्रे एद् धातोः मध्यमपुरुष एकवचनविवक्षायाम् एध् लु थास् इति प्रत्ययः आडागमः अनुबन्धलोपः आ एध् थास्। इदानीं सार्वधातुकसंज्ञा शप् अनुबन्धलोपः आ एध् आ थास् इति अस्ति। अत्र थासस्य इति न भवति। कुतः इत्युक्ते अयं टिल्लकारः न लङ्लकारः अयं ङिल्लकारः। थासस्य इति टितोलस्य थासः से स्यात् इति उक्तम्। अयं टिल्लकारः नास्ति। अतः थास् इत्यत्र सकारस्य ससजुषोरुः इत्यनेन वृत्ते खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गे थाः इति भवति। आ एध् आ थाः। आटश्च इति वृद्धौ ऐध् आ थाः ऐधथाः। ऐदत ऐदेताम् ऐदन्त ऐधथाः ऐधेथाम् ऐधध्वम्। मध्यमपुरुषद्विवचनविवक्षायाम् आथां प्रत्यये आडागमे आ एध् आथाम्। इदानीं सार्वधातुकसंज्ञायां कर्तरिशप् अनुबन्धलोपः आ एध् आ आथाम्। आटश्च इति वृद्धिः ऐध् आ आथाम्। इदानीम् आतोङितः अतः प्रसंगितामाकारस्य इ स्यात् इति इय लोपोयोर्वलि इत्यनेन लोपः ऐध इ थाम्। आद्गुणः इत्यनेन गुणे ऐधे थाम् इति। मध्यमपुरुष बहुवचनविवक्षायां ध्वम् इति प्रत्ययः आडागमः आ एध् ध्वम्। सार्वधातुकसंज्ञा कर्तरिशप् अनुबन्धलोपः आ एध् आ ध्वम्। आटश्च इति वृद्धिः ऐध् आ ध्वम्। इदानीम् ऐधध्वम् मेलने ऐधध्वम्। आटश्च इति वृद्धौ ऐधध्वम्।
एध धातोः लङ्लकारे उत्तमपुरुषे एकवचनविवक्षायाम् इट् प्रत्ययः आडागमः आ एध इट् सार्वधातुकसंज्ञा कर्तरिषप् अनुबन्धलोपः आ एध अ इ आटश्चेति वृद्धिः ऐध अ इ इदानीम् आद्गुणः अकार इकारयोः आद्गुणः इत्यनेन गुणे ऐधे इति। अग्रे उत्तमपुरुषद्विवचनविवक्षायां वहि प्रत्ययः आडागमः धातोः अनुबन्धलोपः आ एध ल आ एध वहि सार्वधातुकसंज्ञा कर्तरिषप् अनुबन्धलोपः आ एध अ वहि आटश्चेति वृद्धिः ऐध अ वहि इदानीम् ऐध वहि इति अस्ति। अतो दीर्घो यनि अदन्तस्याङ्गस्य दीर्घः स्यात् यण्यादौ सार्वधातुके परे इत्यनेन दीर्घे ऐधा वहि। अग्रे एधधातोः लङ्लकारे उत्तमपुरुष बहुवचनविवक्षायां महिं प्रत्ययः अनुबन्धलोपः अडजादीनाम् इत्यनेन आडागमः आ एध महिं महि सार्वधातुकसंज्ञा कर्तरिषप् अनुबन्धलोपः आ एध अ महि आटश्चेति वृद्धिः ऐध अ महि इदानीम् अतो दीर्घो यनि अदन्तस्याङ्गस्य दीर्घस्य दीर्घः स्यात् यण्यादौ सार्वधातुके परे इति दीर्घे ऐधामहि इति रूपं सिद्ध्यति। ग्रहकार्यम् आमेतः इति सूत्रं यथाग्रन्थं व्याख्यात। द्वितीयः प्रश्नः ऐधस्व इति रूपं साधयत। तृतीयः प्रश्नः सवाभ्यां वामौ इति सूत्रस्य अर्थः कः। चतुर्थः प्रश्नः एत ऐ इति सूत्रस्य उदाहरणं किम्। ऐधामहि इति रूपं साधयत। लङ्लकारस्य सर्वाणि रूपाणि लिखत। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्।